श्रीदेव्युवाच भगवन्रूहि तत्स्तोत्रं सर्वकामप्रसादनं यस्य श्रवणमात्रेन नान्यच्छ्रोतव्यमिष्यति यदि मे अनुग्रहकार्य प्रीतिश्चापि ममोपरि तदिदं कथय ब्रह्मन् विमलं यन्महीतले ईश्वर उवाच शृणु देवी प्रवक्ष्यामि सर्वकामप्रसादनं हृदयं भुवनेश्वर्या स्तोत्रमस्ति यशोदयम् ॐ अस्य श्री भुवनेश्वरी हृदयस्तोत्रमन्त्रस्य शक्तिऋषिः गायत्री छन्दः श्रीभुवनेश्वरी देवता हकारु बीजम् ईकारशक्तिरेफतीलकम् सकलमनोवाञ्छितसिद्ध्यर्थे जपे विनियोगः अथ करन्यासः ॐ ह्रीं अङ्गुष्ठाभ्यां नमः ॐ श्रीं तर्जनीभ्यां नमः ॐ ऐं मध्यमाभ्यां नमः ॐ ह्रीं अनामिकाभ्यां नमः ॐ श्रीं कनिष्ठिकाभ्यां नमः ॐ ऐं करतलकरपृष्ठाभ्यां नमः एवम् अङ्गन्यासः ध्यानम् ध्यायेद् ब्रह्मादिकानां कृतजनिजननीं योगिनीं योगयोनिं देवानां जीवनायोज्ज्वलित जयपरज्योतिरुग्राङ्गधात्री शङ्खं चक्रं च बाणं धनुरपि दधति दोस्त्या दुष्काम्बुजातौ मायामाद्यां विशिष्टां भव भव भुवनाम्भूभवाभारभूमिं यदाज्ञयायो जगदाद्यशेषं सृजत्यज श्रीपति रौरसं वा बिभर्ति संहन्ति भवस्तदन्ते भजामहे श्रीभुवनेश्वरीं तां जगज्जननानन्दकरी जयाघ्यां यशस्वनी यन्त्रसुयज्ञयोनिं जितामिदामित्रकृतप्रपञ्चा भजामहे श्री भुवनेश्वरीं तां हरौ प्रसुप्ते भुवनत्रयान्ते प्यनारत्नान्नाभिजपद्मजन्मा विधिस्ततोऽन्धे विदधारयत्पदं भजामहे श्री भुवनेश्वरीं तां न विद्यते क्वापि तु जन्म यस्यान वा स्थिति शान्तिततिकीह यस्याः न वा निरोधेऽखिल कर्म यस्या भजामहे श्री भुवनेश्वरीं तां कटाक्षमोक्षाचरणोग्रवित्ता निवेशितार्णकरुणार्द्रचित्ता सुभक्तयेरातिसमीप्सितं या भजामहे श्रीभुवनेश्वरीं तां यतो जगज्जन्म बभूवयोने स्तदेव मध्ये प्रतिपाति आम्मा तदत्यान्तेऽखिलमुग्रकाली भजामहे श्री भुवनेश्वरीं तां सुषुप्तिकाले जनमध्ययन्त्या यया जनस्वप्नमवैति किञ्चित् प्रबुध्यते जाग्रति जीव एषा भजामहे
श्रीभुवनेश्वरीं तां दयास्फुरत्कोरकटाक्षलाभान्नके त्रयस्या प्रभवन्ति सिद्धा कवित्वमीसि त्वमपि स्वतन्त्रा भजामहे श्रीभुवनेश्वरीं तां लसन्मुखाम्बोरुह मुस्फुरन्तं हृदि प्रणिध्याय दिशि स्फुरन्तः यस्या कृपार्धां प्रविकासयन्ति भजामहे श्रीभुवनेश्वरीं तां यदानुरागानुगतालिचित्राश्चिरन्तन प्रेम परिप्लुताङ्गाः सुनिर्भया सन्ति प्रमुद्य यस्या भजामहे श्रीभुवनेश्वरीं तां हरिर्विरिञ्चिर्हर ईशितार पुरोवतिष्ठन्ति परं नताङ्गाः यस्या समिच्छन्ति सदानुकूल्यं भजामहे श्री भुवनेश्वरीं तां मनुं यदीयं हरिमग्निसंस्थं ततश्च वामश्रुतिचन्द्रसक्तं जपन्ति ये शुसुरवन्दितास्ते भजामहे श्री भुवनेश्वरीं तां प्रसीदतु प्रेमरसार्थचित्त सदा हि स श्रीभुवनेश्वरी मे कृपाकटाक्षेण कुबेरकल्पा भवन्ति यस्या पदभक्तिभाजाः मुदा सुपाठ्यं भुवनेश्वरीयं सदा सतां स्तोत्रमिदं सुसेव्यं सुखप्रदं स्यात् कलिकल्मषघ्नं सुशृण्वतां सं पठतां प्रशस्यम् एतत् हृदयं स्तोत्रं पठेद्यस्तु समाहिता भवेत्तस्येष्टदा देवी प्रसन्ना भुवनेश्वरी ददाति धनमायुष्यं पुण्यं पुण्यमतिं तथा नैष्टिकीं देवभक्तिं च गुरुभक्तिं विशेषतः पूर्णिमायां चतुर्दश्यां कुजवारे विशेषतः पठनीयमिदं स्तोत्रं देवसद्मनि यत्नतः यत्र कुत्रापि पाठेन स्तोत्रस्यास्य फलं भवेत् सर्वस्थानेषु देवेश्य पूतदेह सदा पठेत् इति नीलसरस्वती तंत्रे श्रीभुवनेश्वरी पठले श्रीदेवीश्वर संवादे श्रीभुवनेश्वरी हृदयं संपूर्णम्। श्रीदेव्युवाच भगवन् रूहि तत्स्तोत्रं सर्वकामप्रसादनं यस्य श्रवणमात्रेन नान्यच्छ्रोतव्यमिष्यति यदि मे अनुग्रहकार्य प्रीतिश्चापि ममोपरि तदिदं कथय ब्रह्मन् विमलं यन्महीतले। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि सर्वकामप्रसादनं हृदयं भुवनेश्वर्या स्तोत्रमस्ति यशोदयम् ॐ अस्य श्रीभुवनेश्वरी हृदयस्तोत्रमन्त्रस्य शक्तिऋषिः गायत्री छन्दः श्रीभुवनेश्वरी देवता हकारु बीजम् ईकारशक्तिरेफतीलकम्
सकलमनोवाञ्छितसिद्ध्यर्थे जपे विनियोगः अथ करन्यासः। ॐ ह्रीं अङ्गुष्ठाभ्यां नमः। ॐ श्रीं तर्जन्यीभ्यां नमः। ॐ ऐं मध्यमाभ्यां नमः। ॐ ह्रीं अनामिकाभ्यां नमः। ॐ श्रीं कनिष्ठिकाभ्यां नमः। ॐ ऐं करतलकरपृष्ठाभ्यां नमः। एवं अङ्गन्यासः। ध्यानम् ध्यायेत् ब्रह्मादिकानां कृतजनिजननीं योगिनीं योगयोनिं देवानां जीवनायोज्ज्वलित जयपरज्योतिरुग्राङ्गधात्री। शङ्खं चक्रं च बाणं धनुरपि दधति दोस्त्या दुष्काम्बुजातौ। मायामाद्यां विशिष्टां भवभव भुवनां भूभवाभारभूमिं यदाज्ञयायो जगदाद्यशेषं सृजत्यजश्रीपति। रौरसं वा बिभर्ति संहन्ति भवस्तदन्ते। भजामहे श्रीभुवनेश्वरीं तां जगज्जननानन्दकरी जयाघ्यां यशस्वनी। यन्त्रसुयज्ञयोनिं जितामिदामित्रकृतप्रपञ्चा। भजामहे श्रीभुवनेश्वरीं तां हरौ प्रसुप्ते भुवनत्रयान्ते प्यनारत्नान्नाभिजपद्मजन्मा। विधिस्ततो अन्थे विदधारयत्पदं भजामहे श्री भुवनेश्वरीं तां। न विद्यते क्वापि तु जन्म यस्या न वा स्थिति शान्तिततिकीह यस्याः। न वा निरोधेऽखिल कर्म यस्या भजामहे श्री भुवनेश्वरीं तां। कटाक्षमोक्षाचरणोग्रवित्ता निवेशितार्णकरुणार्द्रचित्ता। सुभक्तयेरातिसमीप्सितं या भजामहे श्रीभुवनेश्वरीं तां। यतो जगज्जन्म बभूवयोने तदेव मध्ये प्रतिपातियां मा। तदत्यान्तेऽखिलमुग्रकाली भजामहे श्री भुवनेश्वरीं तां। सुषुप्तिकाले जनमध्ययन्त्या यया जनस्वप्नमवैति किञ्चित् प्रबुध्यते जाग्रति जीव एषा भजामहे श्रीभुवनेश्वरीं तां। दयास्फुरत्कोरकटाक्षलाभान्नके त्रयस्या प्रभवन्ति सिद्धा। कवित्वमीसि त्वमपि स्वतन्त्रा भजामहे श्रीभुवनेश्वरीं तां। लसन्मुखाम्बोरुह मुस्फुरन्तम् हृदि प्रणिध्याय दिशि स्फुरन्तः। यस्या कृपार्धां प्रविकासयन्ति भजामहे श्रीभुवनेश्वरीं तां। यदानुरागानुगतालिचित्राश्चिरन्तन प्रेम परिप्लुताङ्गाः। सुनिर्भया सन्ति प्रमुद्य यस्या भजामहे श्रीभुवनेश्वरीं तां। हरिर्विरिञ्चिर्हर ईशितार
पुरोवतिष्ठन्ति परं नताङ्गाः यस्या समिच्छन्ति सदानुकूल्यं भजामहे श्री भुवनेश्वरीं तां मनुं यदीयं हरिमग्निसंस्थं ततश्च वामश्रुतिचन्द्रसक्तं जपन्ति येषु सुरवन्दितास्ते भजामहे श्री भुवनेश्वरीं तां प्रसीदतु प्रेमरसार्थचित्ता सदा हि स श्रीभुवनेश्वरी मे कृपाकटाक्षेण कुबेरकल्पा भवन्ति यस्या पदभक्तिभाजाः मुदा सुपाठ्यं भुवनेश्वरीयं सदा सतां स्तोत्रमिदं सुसेव्यं सुखप्रदं स्यात् कलिकल्मषघ्नं सुशृण्वतां सं पठतां प्रशस्यम् एतत् हृदयं स्तोत्रं पठेद्यस्तु समाहिता भवेत्तस्येष्टदा देवी प्रसन्ना भुवनेश्वरी ददाति धनमायुष्यं पुण्यं पुण्यमतिं तथा नैष्टिकीं देवभक्तिं च गुरुभक्तिं विशेषतः पूर्णिमायां चतुर्दश्यां कुजवारे विशेषतः पठनीयमिदं स्तोत्रं देवसद्मनियत्नतः यत्र कुत्रापि पाठेन स्तोत्रस्यास्य फलं भवेत् सर्वस्थानेषु देवेश्य पूतदेहः सदा पठेत् इति नीलसरस्वती तन्त्रे श्रीभुवनेश्वरी पठले श्रीदेवीश्वरसंवादे श्रीभुवनेश्वरी हृदयं सम्पूर्णम्।